ओम विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृद्भूतकृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थाणुर्भूतानि निधिरव्ययः सम्भवो भावनो भर्ता प्रभो प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः पुष्पराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्तुष्टा सविष्टस्थविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रदर्दनः प्रभोतिस्कुब्धान पवित्रं मङ्गलं परम् ईशानः प्राणद प्राणो ज्येष्ठः श्रेष्ठ प्रजाप्रतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमोदरादर्श कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेताः प्रजा भवः अह संवत्सरो व्याल प्रत्यय सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरुच्यतः प्रशाक परिमेयात्मा सर्वयोग विनुसृतः वसुर्वसुमना सत्य समात्मा संमित समः अमोघ पुंडरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषुचिश्रवाः अमृत शाश्वत स्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदांगो वेदवित्कविः लोकाद् लोकाध्यक्षसुराध्यक्षो धर्माध्यक्ष कृता कृतः चतुरात्मा चतुर्व्यूहश्चतुर्द्रष्टश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामन प्रांशुरमोघ शुचिरुर्जितः अतीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः वैद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रिय मायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश वपु श्रीमान् अमेयात्मा महादृदुक् महेश्वासो महीभर्ता श्रीनिवास सतांगतिः अनिरुद्धस्सुरानंदो गोविंदो गोविदाम्पतिः मरीचीर्दमनो हंस सुपर्णो भुजगोत्तमः हिरण्यनाभस्तुतपाः पद्मनाभः प्रजापतिः अमृतः सर्वदृक्सिंह सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरार्यः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्रग्विवाचस्फुतिरुदारदीः अग्रनिर्ग्रामणे श्रीमान् न्यायो नेता समीरनः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृत संप्रवर्धनः अह संवर्तको भवनिरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृत साधुर्जन्नुर्नारायणो नरः अप्रमेयो असंख्येयो प्रमेयात्मा विशिष्ट शिष्ट कृच्युचिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्त श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूप शिपि विष्टप्रकाशनः ओजस्तेजोदितिधरः प्रकाशात्मा प्रतापनः रुद्ध स्पष्टाक्षरो मंत्रश्चंद्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुशशुबिन्दुसुरेश्वरः औषधे जगतः सेतु सत्यधर्म पराक्रमः भूत भव्य भवन्नाथ पवन पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रदुः युगादिकृत युगावर्तो नैको मायो महाशनः अद्रश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्ट शिष्टे च शिखण्डिनो शोभ्रशः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रतित प्राण प्राणदो वासुवानुजः अपान्निधिष्ठानम् अप्रमत्त प्रतिष्ठितः स्कंद स्कंदधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः
अशोकस्तारनस्तार शूर शौर्यजनेश्वरा अनुकूल शतावर्त पद्मी पद्मनिवेक्षण पद्मनाभोरविंदाक्ष पद्मगर्भ शरीर महर्दिरुद्धो वृद्धात्मा महाक्षो गरुडध्वज अतुल शरभो भीम समयोजनो हविर्हरि सर्वलक्षण लक्षण्यो लक्ष्मीवान समितिंजय विक्षरो रोहितो मार्गो हेतु दामोदर सह महीधरो महाभागो वेगवानमिताशना उद्भव क्षोभनो देव श्रीगर्भ परमेश्वरा करणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थान संस्थान स्थानुद्रोहा परधिप परम स्पष्ट तुष्ट पुष्ट क्षुभेक्षणः रामो विरामो विरजो मार्गो नियो नयः वीर शक्तिमतां श्रेष्ठो धर्मो धर्म विदुत्तमः वैकुंठ पुरुष प्राण प्राणदप्नव पृतुः हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुरुदोक्षजा ऋतु सुदर्शन काल परमेष्टि परिग्रह उग्र संवत्सरो दक्ष विश्रामो विश्व दक्षिणः विस्तार स्थावर स्थानु प्रमाणं बीजम अव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अग्निर्विन्नस्तविष्टो भूर्धर्मयूको महामकः नक्षत्रनेविर्नक्षत्री शम श्याम समीहना यज्ञैज्यो महेज्यश्च क्रतुसत्रं सतांगदी सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तम सुमृत सुमुख सूक्ष्म सुघोष सुपद सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापन सोषो व्यापी नैकात्मा नैक कर्म वत्सरो वत्सलो वत्सी रत्न गर्भो धनेश्वरा धर्मकृत धर्मी सदस अक्षरम अक्षरम अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तनेमि सत्वस्थ सिंहो भूत महेश्वरा आदिदेव महादेव देवेशो देव वृद्गुरु उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातना शरीर भूत भुक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतभ सोम पुरजित पुरुषोत्तमः विनयो जय सत्य संदो दाशारः सात्वतां पतिः जीवो विनीता साक्षी मुकुंदो मितुमिक्रमः अम्बो निद्रनन्तात्मा महोदधिशोऽन्तकः अजो महारहस्वाभाव्यो जिता मित्र प्रमोदनः आनंदो नंदनो नंद सत्य धर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपति त्रिपदस्त्रिदशाध्य दक्षो महाशृंग कृतांतकृत महावराहो गोविंद सुषेण कनकांगदी भूयो गभीरोगन गुप्तश्चक्रगदाधरः वेदास्वांगजित कृष्णो दृढ़ संकर्षणोच्युता वरुणो वारुण वृक्ष पुष्पराक्षो महामनः भगवान भगः नंदी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुगति सत्तमः सदन्वाखंड परशु दारुणो द्रविणप्रदा दिविस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामासामगसाम निर्वाणं भेषजंभिषक् संन्यास पृच्छमशान्तो निष्ठा शांति परायणम शुभांग शांति स्रष्टा कुमुद कुलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रिया अनिवर्ति निवृत्तात्मा संक्षेप्ताक्षेमुख शिवः श्रीवत्स वक्षा श्रीनिवास श्रीपति श्रीमतांवरः श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीविभावना श्रीधर श्रीकश्रेय श्रीमल्लोकत्रयाश्रयः स्वक्ष संगशतानंदो नंदिर ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्ण सर्वतश्चक्षु अनिश शाश्वत स्थिरा भूषयो भूषणो भूतिर्विशोक शोकनाशना अर्चिष्मानर्चित कुंभ विशुद्धात्मा विशोधना अनिरुद्धो प्रतिरत प्रद्युम्नो विक्रम कालनेमि निहावीर शौरि शूरजनेश्वरा त्रिलोकात्मा त्रिलोकेश केशव केशिहारी कामदेव कामपाल कामी कांतकृतागमा अनिर्देशो प्रविष्णु वीरो नंतो धनंजया ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्म विवर्धना ब्रह्मविद ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रिया महाक्रमो महाकर्मा महातेजा महोरगा महाकर्तु महायज्वा महायज्ञो महाहवि स्तव्यस्तव प्रियस्तोतम सुधिस्तोतारणप्रिया पूर्ण पूरिता पुण्य पुण्य कीर्तिरनामया मनोजवस्तीर्थ करो वसुरेता वसुप्रदा वसुप्रदो वासुदेव वसुर वसुमना हविः सद्गति सत्कृति सत्ता सद्बुद्धि सत्परायणा शूरसेनो यदुश्रेष्ठ सन्निवास सुयामुनः भूता वासु वासुदेव सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोदा पराजितः विश्वमूर्तिर्महामूर्ति दीप्त मूर्तिर्मूर्तिमान अनेक मूर्तिरव्यक्त शतमूर्ति शताननः एकोनैकसवक् किं यत्तत्पदमुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्ण हेमांगो वरांगश्चन्दनांगदी वीरः विषमशून्यो व्रताशीलचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्य सत्य मेधाधराधरः तेजो वृषो द्विधर सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्याघ्रो नैकुशृंगो गदाग्रजः चतुर्मूर्तिश्चतुर्भावश्चतुर्व्यूहश्चतुर्गतिः
चतुरात्मा चतुर्वेद विदेकपात समावर्तो निवृत्तात्मा दुर्जरो दुरुतिक्रमा दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्या शुभांगो लोकसारंग सुतंतु संतु वर्धना इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमा उद्भव सुंदर सुंदो रत्नलाभ सुलोचना अर्को वाजन शंगी जयंत सर्व विजयी सुवर्ण बिंदु रक्षोभ्य सर्व वागीश्वरेश्वरा महारथो महागर्तो महाभूतो महानिधि कुमुदो कुंद्र कुंद पर्जन्य पावनो नीलः अमृतांशोमृत वपु सर्वज्ञ सर्वतोमुखा सुलभ सूरत सिद्ध शत्रुजि शत्रुतापनः निग्रोधो दुंबुरो श्वत्तश्चानुरांध्रनिषूदनः सहस्राची सप्तजीव सप्तैधा सप्तवाहन अमूर्तिर्नघो चिन्त्यो भयकृत भयनाशना अनुर्बृहत् पुरुष स्थूल गुण निर्गुणो महान अधृत स्वधृत स्वास्य प्राग्वंशो वंशवर्धना भार भृत्पतितो योगी योगिश सर्वकामदः आश्रम श्रमणा श्याम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दंडो दमयिता दमः अपराजित सर्वसो नियंता नियमो यमः सत्वान सात्विक सत्य सत्य धर्म परायणा अभिप्राय प्रियार्होर प्रियकृत प्रीतिवर्धना विहाय सगतिर्ज्योति सुरुचिर उद्भुग विभु रविर्विरोचन सूर्य सविता रविलोचन अनंतो हुत भोक्ता सुखदो नैकजोग्रजः अनिर्विन्न सदा अमर्षि लोकाधिष्ठान मद्भुता सनात सनातम कपिल कपिरव्यः स्वस्तिकृ स्वस्तिकृ स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणा अरोद्र कुंडली चक्री विक्रमयोजित शासनः शब्दातिक शब्द सह शिशिर शर्वरीकरः अक्रूर पेशलो दक्षो दक्षिणा शमिनांवरः विद्वत्तमो वीत भय पुण्य श्रवण कीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुस्वप्ननाशनः वीरः रक्षण संतो जीवन पर्यवस्थिता अनंत रूप अनंत श्री रिजित मन्युर्भयापहः चतुरस्थो गभीरात्मा विदिशो व्यादिशो दिशः अनादि अनादिर्भूर्भो लक्ष्मी सुवीरो रुचिरांगदः जननो जन जन्मादिर्भीमो भीम पराक्रमः आधार आधार निलयो धाता पुष्पः सत्प्रजागरः ऊर्ध्वगः सत्पथाचार प्राणद प्रणवपनः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिका भूर्भुवः स्वस्तरुस्तारः सविता प्रतिपामहः यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहना यज्ञभृत् यज्ञकृत यज्ञ यज्ञभुक् यज्ञ साधना यज्ञान्तकृत यज्ञ गुह्यम अन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नंदन स्रष्टा क्षितिशः पापनाशनः शङ्खभृन्नन्दकी चक्री शारङ्ग धन्वागदाधरः रथाङ्गपाणि रक्षोभ्य सर्वप्रहरणायुधः शङ्खभृन्नन्दकी चक्री शारङ्ग धन्वागदाधरः रथाङ्गपाणि रक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुध ओम नम इति। जय श्री कृष्ण दादा। जय श्री कृष्ण। ओम विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरुच्युतः वृषाकपिरमेयात्मा
सर्वयोगविनिसृतः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिःशुचिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित् कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो चेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुर् अमोघ शुचिरुर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादिदृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पति मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वि वाचस्पतिरुदारधिः अग्रणिर्ब्राह्मणः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्तः सम्प्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशिनः ओजस्तेजोदितिधरः प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधै जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्क्रान्तः कामः कामप्रदः प्रभुः युगादिकृत् युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेश शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतुतः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुर् आदिदेवः पुरन्दरः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभीक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सह महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परं स्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो
धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्रि क्षमक्षामः समीहन यज्ञ इज्जो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सि रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृत् गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जयः सत्यसन्धो दाशारः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महारः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कणकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिविस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामासामगः साम निर्वाणं भेषजं भिषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीनिवास श्रीपतिः श्रीमतां वरः श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमाल्लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वतश्चक्षुर् अनीशश्शाश्वतस्थिरः भूषयो भूषणो भूतिर्शोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमी निहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिहा हरिः कामदेव कामपालः कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः
महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णः पुरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठस् सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एकोनैकः स वक्किं यत्तत्पद्मनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो धृताशीरचलश्चलः अमानिमानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोदितिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गस्तुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारुदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजित् शत्रुतापनः न्यग्रोदोदुम्बरो श्वत्थः चाणुरान्ध्रनिषूदनः सहस्रार्च्यः सप्तजिह्वः सप्तैधः सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्कृशः स्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्यः प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियाहोर्हः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचित् विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजो व्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनात्सनतनतमः कपिलः कपिरप्ययः स्वस्तिदः स्वस्तिकृत्स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रम्युर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणक्षमिणौ वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः
वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रेजितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुविरो रुचिराङ्गदः जननो जनजन्मादिर्भूमो भीमपराक्रमः अधा आधारनिलयो दाता पुष्पः सप्रजागरः ऊर्ध्वगः सत्पथाचारः प्रणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः सुस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञि यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत् यज्ञगुह्यम् अन्नमन्नाद एव च आत्मयोनिस्वयं जातो वैखानः सामगायनः देवकीनन्दनश्रेष्ठा क्षितिशः पापनाशनः शङ्खभृन्नन्दकी चक्री शारङ्गधनवा गदाधरः तथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः शङ्खभृन्नन्दकी चक्री शारङ्गधनवा गदाधरः तथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति